दशमस्कन्धः अथ पञ्चपञ्चाशत्तमोऽध्यायः 55th chapter from sloka 1. श्रीशुक उवाच सर्वमिस्तु वासुदेवांशु दग्धप्राणरुद्रमन्युना देहोपपत्तये भूयः तमेव प्रत्यपद्यत जातो वैदर्भ्या कृष्णवीर्यसमुद्भवः प्रद्युम्न इति विख्यातः सर्वतो अनवमः पितुः शम्बरः कामरूपी हृत्वा टोङ्कमनिर्दशम् तं शम्बरः कामरूपी हृत्वा तोकमनिर्दशम् स विदित्वा आत्मनः शत्रुं प्रास्योदन्वत्यगाद्गृहम् निर्जगार बलवान् मीनस्तोऽप्यपरै सह कालेन महता गृहीतो मत्स्यजीविभिः शम्बराय कैवर्ता उपाजह्नुरुपायनम् महानसं नीत्वा वद्यन्त्वदिति नाद्भुतम् तं शम्बराय कैवर्ता उपाजह्नुरुपायनम् सुधामहानसं नीत्वा वद्यन् स्वचितिनाद्भुतम् तत् उदरे बालम्
अवत्येन्यवेदयन् दृष्ट्वा तदुदरयानं मायावत्येन्यवेदयन् दृष्ट्वा तदुदरे बालं मायावत्येन्यवेदयन् नारदः कथयत् सर्वं तस्याशङ्कितचेतसः नारदः कथयत् सर्वं तस्याशङ्कितचेतसः नारदः कथयत् सर्वं तस्याशङ्कितचेतसः बालस्य तत्त्वमुत्पत्तिं मत्स्य उदरनिवेशनम् बालस्य तत्त्वमुत्पत्तिं मत्स्य उदरनिवेशनम् बालस्य तत्त्वमुत्पत्तिं मत्स्य उदरनिवेशनम् दृष्ट्वा तदुदरे बालं मायावत्येन्यवेदयन् नारदः अकथयत् सर्वं तस्याशङ्कितचेतसः बालस्य तत्त्वमुत्पत्तिं मत्स्य उदरनिवेशनम् कामस्य वै पत्नीरते नाम यशस्विनी कामस्य वै पत्नीरतिर्नाम यशस्विनी सा च कामस्य वै पत्नीरतिर्नाम यशस्विनी मृत्युः निर्दग्धदेहस्य देहोत्पत्तिं प्रतीक्षति मृत्युः निर्दग्धदेहस्य देहोत्पत्तिं प्रतीक्षति मृत्युः निर्दग्धदेहस्य देहोत्पत्तिं प्रतीक्षति सा च कामस्य वै पत्नीरतिर्नाम यशस्विनी मृत्युः निर्दग्धदेहस्य देहोत्पत्तिं प्रतीक्षति पिता शम्बरेण सासूपौदनसाधने पिता शम्बरेण सासूपौदनसाधने निरूपिता शम्बरेण सासूपौदनसाधने कामदेवं शिशुं बुद्ध्वा चक्रे स्नेहं तदार्भके कामदेवं शिशुं बुद्ध्वा चक्रे स्नेहं तदार्भके कामदेवं शिशुं बुद्ध्वा चक्रे स्नेहं तदार्भके निरूपिता शम्बरेण सासूपौदनसाधने कामदेवं शिशुं बुद्ध्वा चक्रे स्नेहं तदार्भके दीर्घेन कालेन सकाष्ठीरूढयौवनः दीर्घेन कालेन सकाष्ठीरूढयौवनः दीर्घेन कालेन सकाष्ठीरूढयौवनः जनयामास नारीणां वीक्षन्तीनां च विभ्रमम् जनयामास नारीणां वीक्षन्तीनां च विभ्रमम् जनयामास नारीणां वीक्षन्तीनां च विभ्रमम् नादिदीर्घेन कालेन सकाष्ठीरूढयौवनः जनयामास नारीणां वीक्षन्तीनां च विभ्रमम् दम्पतिं पद्मदलायते क्षणम् सा दम्पतिं पद्मदलायते क्षणम् सा दम्पतिं पद्मदलायते क्षणम् प्रलम्बबाहुं नरलोकसुन्दरम् प्रलम्बबाहुं नरलोकसुन्दरम् प्रलम्बबाहुं नरलोकसुन्दरम् सौरेणहासोतभितभ्रुवीक्षति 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 प्रेत्या उपतस्थे रतिरङ्गसौरतैः प्रेत्या उपतस्थे रतिरङ्गसौरतैः प्रेत्या उपतस्थे रतिरङ्गसौरतैः दम्पतिं पद्मदलायते क्षणम् प्रलम्बबाहुं नरलोकसुन्दरम्
रामाह भगवान् कार्तिकीमातस्ते मतिरन्यथा रामाः भगवान् कार्ष्णीमातस्ते मतिरन्यथा तामाह भगवान् कार्ष्णीमातस्ते मतिरन्यथा मातृभावम् अतिक्रम्य वर्तसे कामिनी यथा मातृभावम् अतिक्रम्य वर्तसे कामिनी यथा मातृभावम् अतिक्रम्य वर्तसे कामिनी यथा तामाह भगवान् कार्ष्णीमातस्ते मतिरन्यथा मातृभावम् अतिक्रम्य वर्तसे कामिनी यथा उवाच रतिरुवाच नारायणसुतः शम्बरेणावृतो गृहात् नारायणसुतः शम्बरेणावृतो गृहात् भवान् नारायणसुतः शम्बरेणावृतो गृहात् भवन्तेऽधिकृता पत्नीरति कामो भवान् प्रभो अहं तेऽधिकृता पत्नीरतिः कामो भवान् प्रभो अहं तेऽधिकृता पत्नीरतिः कामो भवान् प्रभो उवाच भवान् नारायणसुतः शम्बरेणावृतो गृहात् अहं तेऽधिकृता पत्नीरतिः कामो भवान् प्रभो गत्वा निर्दशं सिन्धौ अक्षिपच्छम्बरोऽसुरः देवत्वा निर्दशं सिन्धो अक्षिपच्छम्बरोऽसुरः एकत्वा निर्दशं सिन्धो अक्षिपच्छम्बरोऽसुरः ग्रसीतदुदरात् इह प्राप्तो भवान् प्रभो मत्स्योग्रसीतोदरात् प्राप्तो भवान् प्रभो मत्स्योग्रसीतोदरात् प्राप्तो भवान् प्रभो एकत्वा निर्दशं सिन्धौ अक्षिपच्छम्बरोऽसुरः मत्स्योग्रसीतोदरात् प्राप्तो भवान् प्रभो जयि दुर्दर्शं दुर्जयं शत्रुमात्मनः तमिमं जहि दुर्धर्षं दुर्जयं शत्रुमात्मनः तमिमं जहि दुर्धर्षं दुर्जयं शत्रुमात्मनः माया शतविधं त्वं च मायाभिः मोहनादिभिः माया शतविधं तं च मायाभिः मोहनादिभिः माया शतविधं तं च मायाभिः मोहनादिभिः तमिमं जहि दुर्धर्षं दुर्जयं शत्रुमात्मनः माया शतविधं तं च मायाभिः मोहनादिभिः परिचोचति ते माता कुररीव गतप्रजा परिशोचति ते माता पुररीव गतप्रजा परिशोचति ते माता पुररीव गतप्रजा पुत्रस्नेहाकुलादीना विवत्सा गौरिवातुरा पुत्रस्नेहाकुलादीना विवत्सा गौरिवातुरा पुत्रस्नेहाकुलादीना विवत्सा गौरिवातुरा परिशोचति ते माता पुररीव गतप्रजा पुत्रस्नेहाकुलादीना विवत्सा गौरिवातुरा एवं ददौ विद्या प्रद्युम्नाय महात्मने प्रभास्यैवं ददौ विद्यां प्रद्युम्नाय महात्मने प्रभास्यैवं ददौ विद्यां प्रद्युम्नाय महात्मने मायावती महामायां सर्वमाया विनाशिनी मायावती महामायां सर्वमाया विनाशिनीं मायावती महामायां सर्वमाया विनाशिनी
शम्बरमभ्येत्य तन्युगाय समाह्वयत् स च शम्बरमभ्येत्य संयुगाय समाह्वयत् स च शम्बरमभ्येत्य संयुगाय समाह्वयत् मुनिशक्यैः समाप्तेपैः क्षिपन् सञ्जनयन् कलिम् अभिषक्तीतमाक्षेपैः क्षिपन् सञ्जनयन् कलिम् अभिषक्तीतमाक्षेपैः क्षिपन् सञ्जनयन् कलिम् स च शम्बरमभ्येत्य संयुगाय समाह्वयत् अभिषक्तीतमाक्षेपैः क्षिपन् सञ्जनयन् कलिम् दीक्षितो दुर्वचुम्बिः पादाहत इवोरगः चक्रामगदापाणिः अमर्षा ताम्रलोचनः समावित्यतरसा प्रद्युम्नाय महात्मने प्रद्युम्नाय महात्मने प्रद्युम्नाय महात्मने प्रक्षिप्य व्यनदन्नादं वज्रनिष्पेषनिष्ठुरम् प्रक्षिप्यव्यनदन्नादं वज्रनिष्पेषनिष्ठुरम् प्रक्षिप्यव्यनदन्नादं वज्रनिष्पेषनिष्ठुरम् गदामाविध्यतरसा प्रद्युम्नाय महात्मने प्रक्षिप्यव्यनदन्नादं वज्रनिष्पेषनिष्ठुरम् तामापतन्ति भगवान् प्रद्युम्नो गदया गदा वदन्ति भगवान् प्रद्युम्नो गदया गदा तामापयन्ति भगवान् प्रद्युम्नो गदया गदा गतास्य शत्रवे क्रुद्धः प्राहिणोत्स्वगदां नृप आस्य शत्रवे क्रुद्धः प्राहिणोत्स्वगदां नृप अमास्य शत्रवे क्रुद्धः प्राहिणोत्स्वगदां नृप तामापतन्ति भगवान् प्रद्युम्नो गदया गदा अपास्य शत्रवे क्रुद्धः प्राहिणोत्स्वगदां नृप श्रीहरये नमः श्री हरये नमः श्री हरये